a battle not fought with swords, but with wisdom, a debate that changed the course of Indian philosophy forever. The clash of two great minds, Adi Shankaracharya and Mandan Mishra. What is the true path to liberation? Is it rituals and karma, as preached by Mandan Mishra? Or is it pure knowledge and self-realization, as taught by Adi Shankaracharya? This legendary debate, set in the heart of Mithila, was not just an argument, it was a test of truth, intellect and dharma. With Ubhaya Bharati, Mandan Mishra's wise wife, as the judge, the challenge was intense. But what happened when Shankaracharya was asked questions he had never prepared for? Watch till the end as we unfold the greatest Shastrartha, philosophical debate in history. Subscribe now and join us on this journey into the depths of Sanatan Dharma. Yatra vivada satatam prachara, yatra vakyani shastra rupani, tatra sanjate munivanini, मिथिलायां वसति ज्ञानी मंडन मिश्रः वेदवाणी कर्म मार्गे स्थिता बुद्धिः यज्ञ कर्मणि तस्य सिद्धिः परम दूरम कश्चन योगी ज्ञान दीपः ब्रह्मज्योति शंकराचार्यः तेजस्वी ज्ञानमेव मुक्तिकारी परम सत्य मार्गद्वयं कर्म व ज्ञानम का गति किं कर्मणा जीवनम यायात् उत ज्ञानम तमोहन्यात् सनातने ही विचार मुक्तिः यत्र प्रश्नः ज्ञानसारः नास्ति बन्धः नास्ति निश्चलता तर्कमूलम धर्मस्य महानता सभासु सज्जम विवादः च न कश्चिद् विजयी जातः मंडन उवाच कर्मणैव धर्मः स्थितः जीवनस्य संदेह सिद्धः शंकर उवाच अज्ञानं तमसा हेतुः ज्ञानमेव जीवन स्मृति यज्ञादिभिः बाह्य कर्माणि न हि चित्तं विम्लायते दिनं गतं रात्रिः गतः न कोऽपि पराजितः तदा उभया भारती मुनिश्रेष्ठा विदुषी प्रथिता शास्त्रार्थे त्वं विजयी जातः परम जीवने किं जानाति किं जायते संसारे सत्यम इत्ययं प्रश्नः उत्तिष्ठति अथ परीक्षायाः महद्भारः यत्र नास्ति ज्ञानस्य पारः योगिनः मनः शुद्धं स्थिरं न तु ध्यातं सांसारिकं वरं ततस्तेन शक्त्या योगिना राजरूपं स्वीकृतं क्षणात् संसारानुभवं प्राप्तं ततः पुनः योग्यः स्थितः अथ विजयं ज्ञान प्राप्तिः संशयं जित्वा सत्यं दृष्टं मंडनः स्वीकृतं मार्गं संन्यासयोगम् आत्मनः स्थितिः एवं ज्ञान ज्योति ज्वलति एकम शिक्षां लोको गृणाति न हिंसा न द्वेषवचनम केवलम सत्यम केवलम श्रवणम मंडनः सुरेश्वराचार्यः जातः संन्यास मार्गे स्थितवान् ज्ञान कर्म समाहितं सनातन धर्मस्य गीते गीते कस्मिन् संस्कृते धर्मः असीमः नात्र संदेह नात्र द्वेष यत्र प्रश्न तत्रोत्तरम यत्र विचारः तत्र ज्ञानम तस्मात् शृणुत जानत ध्यातः पथा भिन्नाः भवन्तु यदा धर्मः सत्यम एकमेव भवति एवं चिंता ज्वाला ज्वलति सततं गूढ़पाठः यं लोकः सम्यग् विजानति न द्वेषस्य युद्धं न व्यर्थं कलहं परं सत्यस्य अन्वेषणं यत्र दुःखम् अपि भवति मंडनः नमति दृष्टिः नवोदयः कर्मस्रोतसि बन्धनं नास्ति पुनः शंकर दीप्तो यदा सत्यं दृष्टं तदा ज्ञातं ज्ञानं कर्तव्यं चैक्यं यतः सनातनः धर्मः अपारः न स्थिरबुद्धेः निश्चलः मार्गः अयं प्रश्नान् स्वीकर्तुं साहसः धारयति यः सत्यं विन्दति स एव धन्यः तस्मात् शृणुत कथामेतां हे जागृतमनः पन्था भिन्ना परं लक्ष्यं सनातनमेव मार्गाः भिद्यन्तां दिशः अपि वलन्तां परं धर्मः सत्यं चैकत्रैव स्थातुं स्तूयि एम्मीन ई आदि